कृत्यै नमः विकृत्यै नमः विद्यायै नमः सर्वभूतहितप्रदायै नमः श्रद्धायै नमः विभूत्यै नमः धन्यायै नमः हिरण्य लक्ष्मी नमः नित्यपुष्टायै नमः विभावर्यै नमः आदित्यै नमः दित्ये नमः अनखायै नमः हरिसम्भा गीतायै नमः लोकशोकविना सन्नायै नमः सुरभ्यै नमः परमात्मिकायै नमः वाचेय नमः पत्मालयायै नमः पत्मायै नमः सुचै नमः स्वाहायै नमः स्वथाय सुधायै नमः आह्लादजनन्यै नमः पुष्टै नमः शिवायै नमः शिवकत्रै नमः सत्यै नमः विमलायै नमः विश्वजनन्यै नमः तु रिद्र्यनाशिन्ये नमः प्रीतिपुष्करिण्ये नमः कान्तायै नमः शुक्लमाल्याम्बरायै नमः दीप्तायै नमः वसुथायै नमः वसुधारिण्ये नमः कमलायै क्रोधसम्भवायै नमः अनुग्रहप्रदायै नमः बुद्ध्यै नमः श्री यशस्विने वसुन्धरायै नमः सदारङ्गायै नमः हरिं नमः हे दायै नमः नृपवेस्मकतानन्दायै नमः वरलक्ष्मी नमः अशुप्रदायै नमः जम्भायै नमः हिरण्यप्राकारायै नमः समुद्रतनयायै नमः जया स्थलस्थितायै नमः विष्णुपत्नी नमः प्रसन्नाक्षी नमः प्रसादाभिमुख्यै नमः प्रभायै नमः चन्द्रवदनायै नमः चन्द्र चन्द्रसहोदर्यै नमः चतुर्भुजायै नमः चन्द्ररूपायै नमः इन्दिरायै इन्दुशीतलायै नमः नारायणायै नमः श्रितायै नमः दारिद्र्यथंसिन्नै देव्यै नमः सर्वोपत्रतवारिण्ये नमः नवदुर्गायै नमः महाकाले नमः ब्रह्मविष्णुसिवात्मिकायै नमः त्रिकालज्ञानसम्पन्ना